नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। निर्माणमेखलायां सुपरिचितनाम्नः कॉन्फिडेंट संघस्य नायकः केरलीयश्च श्री रोय वर्गीस् महोदयः शुक्रवारे सायाह्ने स्वस्य बेंगलूर देशीय कार्यालयमन्दिरे नालिकाशस्त्रेण स्वयं हत्यां कृतवान् अस्ति। दक्षिणेन्दिया राज्येषु निर्माणमेखलायाम् अतिप्रशस्तः सः परेदात्मा निर्माण भूविषयमेखलाम् अभिभाव्य चलचित्रविनोद व्योमयानमेखलासु च स्वस्य योगदानं रचितवान् आसीत्। वर्तमानकाले वाणिज्यरङ्गे सञ्जातानि वित्तसम्मर्दानि नियमपरप्रतिसन्धयश्च येनं मानसिकसङ्घर्षे अबाधयत् इति ज्ञायते। स्वदेशेषु विदेशेषु च ऐक्यरीत्या वाणिज्यकर्मसु व्यापृतः अयं साधारणरीत्या प्रतिसन्धीन् अभिमुखीकर्तुं समर्थः आसीत्। कृत्यसमये निर्माणपद्धत्याः पूर्तीकृत्य जनानां विश्वासं सः अलभत। अन्त्येष्टिः शनिवासरे बेंगलूर कोरमंगलदेशे भवेत्। आयकरकर्मकराणाम् अमितसम्मर्दः एव मरणकारणम् इत्यारोप्य बान्धवाः इति आरोप्य परिवारः आरक्षककार्यालये अनुबन्धनं कृतवान् अस्ति। केरळराज्य IT आयकरकर्मकराः अस्य कॉन्फिडेंट कार्यालयेषु परिशोधनां कृतवन्तः आसन्। बेंगलूर मध्य DCP संघः मरणकारणम् अन्विष्यति। आदराञ्जलयः। विश्वस्मिन् सत्वरवेगे विकसित व्योमयानविपणिः इति ख्यातिं सौदी अरेबिया राष्ट्रम् अलभत। 25-द्विसहस्रतमवर्षे औद्योगिकरेखामनुसृत्य अतीतवर्षमपेक्ष्य 9.6 यात्रिकाणां वर्धना रेखाङ्किता अस्ति। सौदी राष्ट्रस्य 13 अन्ताराष्ट्र 2 आभ्यन्तरविमानपत्तनद्वारा 14.09 कोटि यात्रिकाः यात्रां कुर्वाणः सन्ति। धन्यवादः।